ಅರವಿಂದ ಸಣಸುಂದರಿತ್ವಾ. ಓಂ ಶ್ರೀ ಪರಮಾತ್ಮನೆ ನಮಃ. ಕೀಂ ಕೃಷ್ಣಾಯ ಗೋವಿಂದಾಯ ಗೋವಿಂದ ನವಲ್ಲವಾಯ ನಮಃ. ಓಂ ಭೂರ್ವಸ್ವಃ ರಾಧಾಕೃಷ್ಣಾಭ್ಯಾಂ ಚರಣಾರವಿಂದ ಜುಗಳೇ ಭಕ್ತಿಭೂತ ಕೃಷ್ಣಾಂಜಲಿಂ ಸಮರ್ಪಯಾಮಿ ಧ್ಯಾಯೋ ಧ್ಯಾಯಾಮಿ. ಪ್ರತಿವರ್ಜಿತ ಗೀತಾಧ್ಯಯನಶೀಲಸ್ಯ ಪ್ರಾಣಾಯಾಮ ಪರಸ್ಯ ಚ ನೈವ ಸಂಧಿಃ ಪಾಪಾನಿ ಪೂರ್ವಜನ್ಮ ಕೃತಾನಿ ಚ ಮಳನಿರ್ಮೋಂಚನಂ ಪುಂಸಾಂ ಜಲಸ್ನಾನಂ ದಿನೇ ದಿನೇ ಸಕೃತ್ ಗೀತಾಂಬಸಿ ಸ್ನಾನಂ ಸಂಸಾರ ಮಳನಾಶನಂ ಗೀತಾ ಸುಗೀತಾ ಕರ್ತವ್ಯಾ ಕೀಮಣೈಃ ಶಾಸ್ತ್ರವಿಸ್ತರೈಃ ಜಾ ಸ್ವಯಂ ಪದ್ಮನಾಭಸ್ಯ ಮುಖಪದ್ಮಾದ್ ವಿನಿಶ್ರುತಾ ಭಾರತಾಮೃತ ಸರ್ವಸ್ವಂ ವಿಷ್ಣೋರ್ವಕ್ತ್ರಾದ್ ವಿನಿಶ್ರುತಾಂ ಗೀತಾ ಗಂಗೋದಕಂ ವಿತ್ವಾ ಪುನರ್ಜನ್ಮ ನ ವಿದ್ಯತೆ. ಸರ್ವಾಪನಿಷದ ಗಾವೋ ಪಶ್ಯೇತಾಂ ಪಾಂಡುಪುತ್ರಾಣಾಂ ಆಚಾರ್ಯ ಮಹತೀಂ ಚ ಮೋಂ ವಿಡಿವಾಂ ದ್ರುಪದಪುತ್ರೇಣ ತವ ಶಿಷ್ಯೇಣ ಧೀಮತಾ. ಅತ್ರ ಸೋರಾಮಹೇ ಶ್ವಾಸ ಭೀಮಾರ್ಜುನ ಸಮಾಜುಧಿ ಜುಜುಧಾನೋ ವಿರಾಟಶ್ಚ ದ್ರುಪದಶ್ಚ ಮಹಾರಥಃ ದೃಷ್ಟಕೇತೋಶ್ಚ ಕೀತಾನಃ ಕಾಶಿರಾಜಶ್ಚ ವೀರ್ಯವಾನ್ ಪುರುಜಿ ಕುಂದೈ ಭೋಜಶ್ಚ ಶೈವ್ಯಶ್ಚ ನರಕುಂಭವಃ ಜುಧಾಮನ್ಯುಶ್ಚ ವಿಕ್ರಾಂತ ಉತ್ತಮೋಜಾಶ್ಚ ವೀರ್ಯವಾನ್ ಶೋಭದ್ರೋ ದ್ರೌಪದೇಯಶ್ಚ ಸರ್ವ ಏವ ಮಹಾರಥಃ ಅಸ್ಮಾಕಂ ವಿಶಿಷ್ಟಾಜೇತಾನ್ನಿಬೋಧ ದಿಜೋತ್ತಮ ನಾಯಕಾ ಮಮ ಸಂನ್ಯಸ್ಯ ಸಂಜ್ಞಾರ್ಥಂ ತಾನ್ ವವೃಮಿತೆ ಭವಾನ್ ಭೀಷ್ಮಶ್ಚ ಕರ್ಣಶ್ಚ ಕ್ರೂಪಶ್ಚ ಸಮಿತೀಂಜಯಃ ಅಶ್ವತ್ಥಾಮ ವಿಕರ್ಣಶ್ಚ ಸೋಮದತಿ ತಥೈವ ಚ ಅನ್ಯೇ ಚ ವಹವಃ ಸೂರಾ ಮದರ್ಥೇ ತ್ಯಕ್ತ ಜೀವಿತಃ ನಾನಾಶಸ್ತ್ರ ಪ್ರಹರಣಃ ಸರ್ವೇ ಯುದ್ಧ ವಿಶಾರದಃ ಅಪರ್ಯಾಪ್ತಂ ತದಸ್ಮಾಕಂ ಬಲಂ ಭೀಷ್ಮಾಭಿರಕ್ಷಿತಂ ಪರ್ಯಾಪ್ಯಂ ತೀರ್ಥಮೇತೇಷಾಂ ಬಲಂ ಭೀಮಾಭಿರಕ್ಷಿತಂ ಅಯನೇಷು ಚ ಸರ್ವೇಷು ಚತಾ ಭಾಗಂ ಅವಸ್ಥಿತಃ ಭೀಷ್ಮೇವ ರಕ್ಷ್ಯಂತೋ ಭವಂತಃ ಸರ್ವೈವ ಹಿ. ತಸ್ಯ ಸಂಜನಯನ್ ಹರ್ಷಂ ಕುರು ವೃದ್ಧ ಪಿತಾಮಹ ಸಿಂಹನಾದಂ ವಿನದ್ಯೈ ಚೈಃ ಸಂಘಂ ತದ್ಮೋ ಪ್ರತಾಪವಾನ್ ತತಃ ಸಂಘಾಶ್ಚ ಭೈರ್ಯಶ್ಚ ಪಣವಾನಕಗೋಮುಖಃ ಸಹಸೈವಾಭ್ಯನ್ಯಂತ ಸ ಶಬ್ದಸ್ತುಮುಳೋಭವತ್ ಸೈತೈರ್ಹೈರ್ಜುಕ್ತಿ ಮಹತಿ ಚಂದನೆ ಸ್ಥಿತೌ ಮಾಧವಃ ಪಾಂಡವಶ್ಚೈವ ದಿವ್ಯೌ ಸಂಘೌ ಪ್ರದಾತ್ಮತುಃ ಪಾಂಚಜನ್ಯಂ ಹೃಷೀಕೇಶೋ ದೇವದತ್ತಂ ಧನಂಜಯಃ ಪೌಂಡ್ರಂ ದಧ್ಮೌ ಮಹಾಸಂಘಂ
भीमकर्मा प्रकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुगोसो मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्च अपराजितः द्रुपदो द्रौपदेयाश्च सर्वसः पृथिवीपते श्रोवदश्च महाबाहो सङ्गान्दध्मो पृथक् पृथक् सघोषधातराष्ट्राणां हृदयानि व्यदराय नवश्च पृथिवीं चैव तुमुडो व्यनुनादयन् अथ व्यवस्थितां दृष्ट्वा धातराष्ट्रान् कविध्वजः प्रभृते शस्त्रसम्पादे धनुरुद्यमे पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुनो वाच सेनयोर्भयर्मध्ये रथं स्थापय मे अच्युत जावदेता निरक्षेहं जोधुकामान्वस्थितान् कैर्मेहासजोध्यम् अस्मिन् रणसमुद्यमे जस्यमानानवक्षेहं ज एत्रेत्र समागतः धातराष्ट्रस्य दुर्वृधे जुदे प्रियति प्रियचिकित्सर्व संजोवाच एवमुक्तो हृषीकेशो गुडकेशन भारत शनयोर्भयर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीखिताम् उवाच पार्थवस्यैतान् समवेतान् कुरुनिति तत्रापश्य स्थितान् प्राप्तः पितॄनतः पितामहान् आचार्यन् मातुलान् भातॄन् पौत्रान् पौत्रान् सखींस्तदा शुश्रूरान् सुहृदश्चैव शनयोर्भयोऽपि तान् समीक्ष्य सकुन्तेः सर्वान् बन्धून् अवस्थितान् कृपया परयापविष्टो विषेदन्तीम् अब्रवीत् अर्जुन उवाच दृष्टेमं स्वजनं कृष्ण जुजुष्टुं समुपस्थितं सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपुतश्च शरीरे रोमहर्षश्च जायते गण्डिवं संस्रते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमितानि च पश्यामि विपरीतानि केशव न च श्रेयोन् पश्यामि हत्वा स्वजनमाहवे न कङ्के विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगेर्जीवितेन वा जयसामर्थे कङ्कितं नो राज्यं भोगः सुखानि च तैमे अवस्थिता युद्धे प्राणं त्यक्ता धनानि च आचार्यः पितरः पुत्रास्तदेव च पितामहः मातुलः श्वश्रः पौत्राः स्यालः सवन्दिनस्तथा एतान्नहन्तुम् इच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महि कृते निहत्य धातराष्ट्रन्नः न का प्रीतिः स्या जनार्दन पापे ववाश्रये तस्मान् हत्वेतनाततायिनः तस्मारा वयं हन्तुं धातराष्ट्रन् स्वबन्धवान् स्वजनमि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभपहत चेतसः कुलघया कृतं दोषं मित्रदोहे च पातकं कथं न ये अस्माभिः पापादस्मान् कर्तितुं कुलघया कृतं दोषं प्रपश्यद्भिः जनार्दना कुळखे प्रणश्यन्ति कुळधर्माः सनातनः धर्मे नष्टे कुळं कृष्णाधर्मो विवेवत्युत अधर्माभिवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वासने जायते वर्णशङ्करः शङ्करो नरकायव कुळज्ञानं कुळस्य च पतन्ति पितरो हेश्यां लुप्तपिण्डोदकक्रियाः दोषैरतैः कुळज्ञानं वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके अनियतं वासो भवतीत्यनुशुश्रुम बहुवद महत्पापं कर्तुं व्यवस्थिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः यदि मां प्रतिकारम् अस्त्रं शस्त्रपाणयः धातराष्ट्ररणे हन्यौ तस्मेख्यवन्तरं भवेत् सञ्जय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः भोजन करू का
Yeah.
Yeah.
तत्वतः
शक्तादेहमुनर्जन्म नैति मामेति स अर्जुन वीतरागभयक्रोधा मन्मयामापुश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागतः ये यथा मां प्रपद्यन्ते तं तथैव भजाम्यहं मम वर्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः सङ्ख्यतः कर्मणां सिद्धिं जगन्त इह देवतः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्ता अपि मां विद्यकर्तारव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो अभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्ष्यवि पूर्वकर्मेव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किम कर्मेति कवयोऽप्यद्य महितः तते कर्म प्रवक्ष्यामि जज्ञात्वा मुक्ष्यसे अशुभात् कर्मणो यपि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्मजः पश्येत् कर्मणि च कर्मजः स बुद्धिमान् मनुष्येषु सुक्तः कृतश्न कर्मकृत् जस्य सर्वे समारम्भाः कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणं तमाहुपण्डितं बुधः त्यक्ता कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशी हि चित्तात्मा त्यक्तसर्वपरिग्रह शारीरं केवलं कर्म कृवाप्नोति किल्बिषं जदृचा लाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः सम्मः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः जज्ञायाचरतः कर्म समग्रं प्रवीलियते ब्रह्माणिपणं ब्रह्माहवीर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः परिपासते ब्रह्माग्नावापरे यज्ञं यज्ञेनैव पूजिह जुहति श्रोत्रादीनिन्द्रियाणीन्द्रियसंयमाग्निषु जुहति शब्दादीन् विषयान्यन्येन्द्रियाग्निषु जुहति सर्वान्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमजोगाग्नौ जुहति ज्ञानदीपिते द्रव्यजज्ञास्ते जोपोजज्ञा जोगजज्ञास्तथापरे स्वाध्यायज्ञानजज्ञाश्च जतयः संसितव्रताः अपाने जुहोति प्राणं प्राणे अपानं तथा परे प्राण अपानगतिरुद्ध्वा प्राणायाम परायणः अपरे निहताहारः प्राणं प्राणेषु जुहोति सर्वे अप्यते यज्ञवीतो यज्ञपीक्ष्यपितकल्मषः यज्ञशिष्टामृतो भोजो जान्ति ब्रह्म सनातनं नायं लोकस्य यज्ञस्य कुतोऽन्य कुरुसत्तम एवं बहुविधा यज्ञा विदता ब्रह्मणो मुखे कर्मजान् विधितान् सर्वानेवं ज्ञात्वा विमुख्यसे श्रेयान् द्रव्यमया यज्ञा ज्ञानयज्ञः परं तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसम्याप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः जज्गत्वा न पूर्णमोहमेवं जास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यमात्मनि यथोमयी अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि जथैधांसि समिदो अग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं जगौ संसिद्धिः कालेन आत्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः सन्ततेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोको अस्ति न पुरो न सुखं संशयात्मनः योगसन्न्यस्य कर्माणं ज्ञानसञ्चिन संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृतस्थं ज्ञानसिनात्मनः चित्वेन संशयं योगम् आतिष्ठो तिष्ठ भारत ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगनामतत्त्वाध्याय श्रीकृष्णाय गोविन्दाय गोविन्दोल्लभाय समर्पयामि नमो नमः श्रीपरमात्मने नमः।
पञ्चमध्याय कर्मसन्न्यासयोगोऽर्जुनोवाच संन्यासं कर्मणां कृष्णा पुनर्योगं च संससी जचेयेतयोरेकं तन्मे ब्रूहि सुनिश्चिताम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकराभूतस्यस्तु कर्मसन्न्यासात् कर्मयोग विशिष्यते। ये अहि नित्या संन्यासी जानोदेष्टि न कांक्षति निर्द्वन्द्वहि महाबाहो सुखं बन्धा प्रमुच्यते। सांख्यं योगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमपश्यत सम्यक् उभयोर्विन्दते फलं। यत्सङ्ख्यैः प्राप्यते स्थानं तद्योगैः अपि गम्यतो। एकं सांख्यं च योगं च पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्नोतु अजोगतः योगयुक्तो निर्ब्रह्मा न चिरेणाधि गच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित्। पश्यन् शृणु स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वापन् श्वसन् प्रलपन् विसृजन् गृह्णन् उस्मिशन् निमिशन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मण्यध्याय कर्माणि सङ्गं त्यक्ता करोति यः लिप्यते न स पापेन पद्मपत्रमिभामस। कायेन मनसा बुद्ध्या केवलैः इन्द्रियैः अपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्तात्मशुद्धये। युक्ताः कर्मफलं त्यक्ता शान्तिमाप्नोति नैष्ठिकीम्। युक्तः कर्म कामकारेण फले शक्तो निबध्यति। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशि नवद्वारे पुरे देहि नैव कुर्वन् कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलं संयोगं स्वभावस्तु प्रवर्तते। नादते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तद्ज्ञानं येषां नासीत् आत्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं। तद्बुधयस्तदात्मा तिष्ठत्परायणाः गच्छन्त्यमनरावृतिं ज्ञाननिद्रुतकल्मषः। विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि सुनिश्चैव सोपाके च पण्डिताः समदर्शिनः। यही वदेर्जितः स्वर्गो येषां साम्यस्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः। न प्रभुष्येत् प्रियं प्राप्य नोद्येजेत् प्राप्य च प्रियम्। स्थिरबुधिर्समुढो ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शे स्वसत्तात्मा विदित्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षय श्नुते। जेहि संस्पर्शा भोगा दुःखादो नयते आद्यन्तवन्तः कुन्तेय न तेषु रमते बुद्धः। शक्नोति हैवाजः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। जो अन्तःसुखो अन्तरारात्मन्तयोतिरेवजः स योगी ब्रह्मनिर्वाणं ब्रह्मबुधो अधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयः अखिलकल्मषः क्षेणदेधा जदात्मनः सर्वभूतहितेरतः। कामक्रोधविजुक्तानां जतीनां जतचेतसाम् अवितो ब्रह्मनिर्वाणं वर्तन्ते विदितात्मनां। स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुः चैववान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नास्याभ्यन्तरचारिणौ जतेन्द्रियमनर्बुद्धिर्मुनिर्मोक्षपरायणः। विगते चाभयक्रोधो सदा मुक्त एव सः। भोक्तारं यज्ञतपसा सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मांसन्ति मुच्छति। ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगनाम पञ्चमध्यायः। ॐ श्रीकृष्णाय गोविन्दाय गोपीचन्द्रवल्लभाय स्वाहा। पुष्पं समर्पयामि। नमो नमः श्रीपरमात्मने नमः। अथ षष्ठोऽध्यायात्मसंयोगयोः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स संन्यासी च योगी च न निरग्निः च क्रियः। जं संन्यासमिति प्राहुर्योगं तद्वेति पाण्डव न ह्यः संन्यस्तं गङ्कल्प योगी भवति कश्चन। आरुरुक्ष्यो मुनेर्योगं कर्मकारणमुच्यते। योगारूढस्य तस्यैव समः कारणमुच्यते। यदा हि इन्द्रियाण्यर्थेषु न कर्मस्वनुसजते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते।
उदरेदात्मन आत्मानं नात्मानं वसादयेत् आत्मेव ह्यात्मानं बन्धुरात्मनेत्रे रिपुरात्मनः बन्धुरात्मानात्मनसस्य जेनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मै शत्रुवात् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानोपमानयोः ज्ञानविज्ञानतृप्तात्मा कुटस्थो विजते विजितेन्द्रियाः युक्त इत्युच्यते योगी समलुष्टाश्च काञ्चनः श्रुहन्मित्रार्च दासीदस्य मध्यस्य देश्य बन्धुस्सु स्वादुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सन्ततात्मानं रहसि स्थितः एकाकी तत चितात्मा निरासीरपरिग्रहः शुचो देशे प्रतिष्ठाप्य स्थिरमानसनमात्मनः नान्युचितं नातिजेनिजं जैडादीनकुशोत्तरं तदैकाग्रमणः कृत्वा जत चितेन्द्रियक्रियः उपविश्यासने युञ्ज्या योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः संप्रेक्ष्य नसिकाग्रं स्वं दिशश्चान अवलोकयान् वसप्रसदात्मा विगतर्भि ब्रह्मचारी प्रतिष्ठितः मनः संयम्यमचितो युक्त आसीदमत्परः जुञ्जन्नेव सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरं मत्संसहामधिगच्छति नात्यस्नतस्तु योगोऽस्तु योगोऽस्ति न चैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव अर्जुन युक्तहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योग भवति दुःखः जदा विनयितं चित्तमात्मेनावस्थित तिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गदेशो भवास्पृता योगिनो जतचितस्य जुञ्जतो जोगमात्मनः यत्र परमेते चित्तं निरुद्धं जोगसेवया यत्र चैवात्मनात्मानं पश्यनात्मनि तुष्यति सुखमात्यन्तनिकं जतद्बुधिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थित चलति तत्त्वतः जङ्लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः जस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तङ्विद्यादिदुःखसंयोगवियोगं योगसङ्गीतं स निश्चयेन भक्तयुक्तव्यजोगो अनिर्विणचेतसा सङ्कल्पप्रभावान् काम्यांस्त्यक्ता सर्वान् शेषतः मनसैर्वेन्द्रियग्रामं विनियम्य समन्ततः ॐ सन्निः शनैरूपर्मिदबुद्ध्या धृधृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् जतो जतो निश्चरति मनस्सञ्चलमस्थिरं ततोस्ततो नियम्यै तदात्मनेऽप्यवंशं न्यायेत् प्रशान्तमनसं नेयं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम् जुञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्श्यम् अत्यन्तं सुखमश्नुते सर्वभूतस्तात्मानं सर्वभूतानि चात्मनि इक्ष्यते जोगयुक्तात्मा सर्वत्र समदर्शनः जोङ्मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे प्रणश्यति सर्वभूतास्थितं यो मां भज्यते यत्त्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मानोपम्येन सर्वत्र सम्मं पश्यति जो अर्जुन सुखं भजति सुखं दुःखं स योगी परमो मतः अर्जुनोवाच जोऽयं जगस्तोया रुक्तः साम्येन मधुसूदन एतस्यां न पश्यामि चञ्चलत्वास्थितिं स्थिरां चञ्चलं हि मनः स्पृश्न प्रमाधि बलवद्दृढां तस्याहं निग्रहं मन्ये वायुरिव दुष्कृणम् वायुरिव दुष्करं श्रीभगवानुवाच असंशयमहाबाहो मनोदुर्निर्गहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते आसञ्जतात्मना योग दुष्प्रापयति मे मतिः वश्यात्मना तु जगता शक्ये अवाप्तुमुपायतः अर्जुनोवाच अजतिः श्रद्धयोपेतो योगाचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कचिनो भयो विभ्रष्टश्चिन भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि
एतन्निसंशयं कृष्ण चेतुर्महर्षिशेषतः त्वदन्यः संशयास्य चेतानो ह्यपपद्यते श्रीभगवानुवाच पार्थनैव ह नाम द्रविनाशस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकानुशिष्व शाश्वतिः समाः शुचीनां श्रीमदाङ्गैः जोगभ्रष्टोऽभिजायते अथवा जोगिनामेव कुले भवति धीमताम् एतदि दुर्लभतरं लोके जन्मजद्रीजदीदृशाम् तत्र तं बुधिसंजोगं लभते को ब्रहदेहिकां जतते च ततो भूया संसिदौ गुरुनन्दना पूर्वाभ्यासेन तेनैव ह्रियते ह्यवसोऽपि सः जिज्ञासुरोऽपि योगस्य शब्दब्रह्मादिवर्तते प्रजत्नाद्यत्यमानस्तु योगी संसुध किल्विषः अनेकजन्म संसदिस्तो जातिप्राङ्गति तपस्येवाधिको योगी ज्ञानिनो भविमतोऽधिकः कर्मभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गन्तेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्तो तमो मतः ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयोगयोग नाम षष्ठोऽध्यायः ॐ क्लीं कृष्णाय गोविन्दाय गोपीयन्नवल्लवाय नमः राधाकृष्णाभ्यां चरणारविन्दयुगले भक्तिपूतपुष्पाञ्जलिं समर्पयामि गन्धेन करकृष्टिविधाय ॐ श्रीपरमात्मने नमः अथ सप्तमध्याय ज्ञानविज्ञानयोग श्रीभगवानुवाच मया शक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रमं यथा ज्ञास्यसि तच्छृणु ज्ञानं देहं सर्वविज्ञानमेदं वक्ष्यामशेषतः यज्ज्ञान्त्वा नेह भूयो अन्यज्ज्ञान्त्यव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिज्जतति सिद्धये जततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो अनलो वायुः खङ्मनो बुधिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिः अष्टधा अपयम् अपरेयतीमित्युस्तन्वां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो जयेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपराधय अहं कृष्णस्य जगतः प्रवाहः प्रलयस्तथा मतः परन्तरं नान्यत् किञ्चिदति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कुन्तेय प्रभास्मि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पुरु पौरुषं नृषु पुण्यगन्धः पृथिव्यां च तेजस्स अस्मि विभावसौ जीवनं सर्वभूतेषु तपश्च अस्मि तपस्विषु बीजम सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामराग विवर्जितं धर्माविरुद्धभूतेषु कामस्मि भरतस्रवा जे चैव सात्विका भावराजस्तामस्तामश्च जे मत एव जितान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैर्भैरभिः सर्वमिदं जगत् मोहितं नाभिजानाति मां मेभ्यः परमम् अव्ययम् दैवी हस्या गुणमयी मम माया दुरत्यया मामेव च प्रपद्यन्ते मया मेतं तरन्ति ते न मां दुष्कृतेन मूढाः प्रपद्यन्ते नराधमाः मायाया प्रभृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजते मङ्गनाः सुकृतेनोऽर्जुन आर्तो जिज्ञासुरथार्थी ज्ञानी च भरतस्रव तेषां ज्ञानी नित्यजुक्त एतभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थमहं स च मम प्रियः उदाराः सर्व एवेत ज्ञानी त्वामेव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुमतां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा स दुर्लभः कामेस्तेस्ते हृदयज्ञानः प्रपद्यन्तेऽन्यवेवतः तं तं नियमामास्ताय प्रकृत्यान्यतः स्वया जो जो जां जान्तनुं भक्तः श्रद्धया चितुमिच्छति तस्य तस्य जलां श्रद्धां तामेव विदधाम्यहं सदया श्रद्धया युक्तस्तस्याराधनमहिमिहते लभते च ततः कामान्मयेव विहितान् हितान्
अन्तमतुः फलं तेषां तदभवत्यल्पमेधसां देवान्येव जगन्ति मद्भक्ता जान्ति मामपि अव्यक्तं व्यक्तिमापणं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममापेयमनुत्तमम् नाम प्रकाशः सर्वस्य जोगमाया समावृतः मूढोऽयं नाभिजानाति लोकमामहंजमाव्ययम् वेदाहं समतितानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु ते वेद कश्चन एषा देश समुदेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे जान्ति परं तप जेशं त्वद्गन्तं पापं जनानां पुण्यकर्मणां ते द्वन्द्वर्मोहविमुक्ता निर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमुक्ष्याय मामाश्रित्य जतन्ति ते ब्रह्मतद्विदुः कृतस्नमध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधिजज्ञं च जगे विदुः प्रयाणकाले अपि च मं ते विदुर्युक्तचेतसः ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गोविन्दाय स्वाहा समन्विता उपनिषत्सु ब्रह्मविद्यायां श्रीयोगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविद्यानुयोगो नाम सप्तमोऽध्याय समर्पयामि नमस्कारं समर्पयामि पुंसि परमात्मने नमः अथ अष्टमध्यायः अक्षरब्रह्मयोग अर्जुनोवाच किं तद्ब्रह्म किमध्यामं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदेवं किमुच्यते अधिजज्ञः कथं कोऽत्र देहे अस्मिन् मधुसूदन प्रयाणकाले च कथं गेहोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावाध्यात्ममुच्यते भूतभावो भवद्करो विसर्गः कर्मसङ्गितः अधिभूतं क्षरो भावः पुरुश्च पुरुषश्च अधिदैवतम् अधिजज्ञो अहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मरन् मृत्वा कलेवरं जः प्रयाति स मद्भावं जाति नस्त्यत्र संशयः जं जं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेव ते कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरजुध्य च मयर्पितमनुबोधिर्च मामेव शिष्य संशया अभ्यासजोगजोक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं जातिपार्थानुचिन्तयन् कविं पुराणमनुषा सीतारां मनोयरण्यान् समनुस्मरेज्यः सर्वस्य धातारवचिन्त्य रूपम् आदित्यवर्णं तमसा परस्तात् प्रयाणकाले मनसाचलेन भक्त्याजुक्तो जगोबलेन चैव भूर्भोर्मध्ये प्राणमावश्य सम्यक् सतं परं पुरुषमोपैति दिव्याम् यदक्षरं वेदवेदो वदन्ति विशन्ति यज्जतयो वितरागः यदि छन्दो ब्रह्मचर्यं चरन्ति तदेपदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धन्याध्यायात्मनः प्राणमास्थितो जोगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजनं देहं स याति परमां गतिम् अनन्यचेताः सततं जो मां स्मरति नित्यशः तस्याहं सुल्लभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःक्षालयं शाश्वतां नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्मन् भुवनालोकाः पुनरावर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयोगपर्यन्तं मज्जद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंयोगे भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे असवसः पार्थप्रभवत्यहरागमे परस्तस्मात् भावो अन्यन्यव्यक्तव्यव्यक्तः सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तक्षर इत्युक्तस्तमाहुः परमां गतिं जं प्राप्यं न निवतन्ते तद्धाम परमं मम
पुरुषः सपरः पार्थ भक्त्या लभस्त्वन्यन्यया यस्यन्त्यस्थानि भूतानि येन सर्वमिदं ततां जत्र काले त्वनावृतिम् आवृतिं चैव योगिनः प्रयता जान्ति तं कालं वक्ष्यामि भरतस्रव अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तराणायां तत्र प्रयता गच्छन्ति ब्रह्म ब्रह्मवेदो जनः धूमो रात्रि सदा कृष्ण षण्मासा दक्षिणायन् तत्र चान्द्रवसं यद्योगिं प्राप्य निवृत्तते शुक्ल कृष्णे गतिह्यते जगता शाश्वती मते एकया जात्यनावृति मन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगो युक्तो भवार्जुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत्पुण्यफलं प्रतिष्ठितम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुप्यति चाद्याम् ॐ जय जय विद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमाध्यायः ॐ श्री कृष्णाय गोविन्दाय गोविन्दो नमः नमो राधाकृष्णाय व्यासचरणारविन्दतुले समर्पयामि गम्यनकरगोष्ठी विधाय श्री परमात्मने नमः राजवेदा राज्यभुयजोग श्री भगवान् उवाच इदं तु देवयतमं प्रवक्ष्याम्यनु सुयवे ज्ञानं विज्ञानसहितं जज्ञत्वा मुख्यस्य अशुभात् राजविद्या राजगुह्यं पवित्रविदमुत्तमं प्रदक्ष्या भगवं धर्म्यं सुसुखं कर्तुमप्ययम् अश्रद्धदानः पुरुषा धर्मस्यास्य परं तप अप्राप्यमङ्गिवदन्ते मृत्युसंसारवर्मणि मया तदविदं सर्वं जगद्व्यक्तमूर्तिना मदस्थानि सर्वभूतानि न चाहं तिष्ठ्यवस्थितः न चमस्तानि भूतानि पश्य मे योगमेश्वरं मूर्तवर्ण च भूतस्थ ममात्मभूतभावनः यदाकाशस्य नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मतस्थानि उपराधय धारय सर्वभूतानि कौन्तेय प्रकृतिं जान्ति मामिकां कल्पके पुनस्तानि कल्पादो विसृज्याम्यहं प्रकृतिं सामवस्तभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृतस्नावसं प्रकृति वसा न च मान्तानि कर्माणि निवधन्ति धनञ्जय उदासीनो वादासीनवसक्तं तेषु कर्मसु मया दक्षिण प्रकृतिः श्रूयते सतराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मं गुढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोक्षसाधोकर्मण मोघज्ञानविचेतसः राख्यशिवासुरीं चैव प्रकृतिमोहिनं श्रिताः महात्मानस्तु मां पार्थदैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमवयं सततं क्रियत्ययन्त्यो मां चतश्चन्द दृढपदाः नमस्यन्त्यश्च मां भक्त्या नित्ययुक्त उपासते ज्ञानयज्ञेन चाप्येन जजन्तु मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतमुखा अहं क्रतोरहं यज्ञ सोदामहोसदम् मंत्रोहमवैज्ञ महमग्निरहम हुता पितामह से जगत माता धाता पितामह वेद्य पवित्र ओंकार ऋक्षामजुरेव च कविर्भर्ता प्रभु साक्षी निवास स्मरण सुहुर् प्रवह प्रलय स्थान निदान विजय अव्यय तपाम्यहम महम वर्षम निगृणाम्य मृत्युता च अमृत से मृत्युश्च सदा सदा अर्जुन दैविद्यामसोमपाहा भूतपापाज्ञरिष्ट सर्वतिं पाठयन्ते च पुण्यमाचार्य सुरेन्द्रलोकमस्मदि दिव्यं दिवि देवभोगान् ते तं भूत्वा स्वर्गलोकं विशालं हीने पुण्यमर्त्यलोकं विशन्ति एवं त्रयी धर्मानुप्रपन्ना गतागतं कामकामलभन्ते अनन्यश्चिन्तयन्तो माङ्गिरणा प्रयुपासते तेषां नित्यविदुक्तानां योगक्षेमं वहाम्यहं ये च विनिन्य देवता भक्तजनजनसुदया नीत्वा ते मामेव कुन्तेय दजन्त्य विधिपूर्वकम् अहं ईशानज्ञानं भोक्ता च प्रभुरेव च नातु जातिदेव प्रदा देवान् पितृन् जाति पितृव्रताः भूतानि जाति भूतेज्वा जाति मज्जानितो न अपि मां पत्रं पुष्पं फलं तोयं जो मे भक्त्या प्रयच्छति तदा प्रत्यम कृते प्रश्नामि प्रयतात्मनः यत्करोषि जतस्नासि जजुहसि जदाति जद्भवष्यसि कुन्ते आत्मगुरुस्वमदर्पणं शुभाशुभफलरैवं मोक्ष्यसि कर्मबन्धने हि संन्यासो जगदुक्तात्मा विमुक्त मां पश्यसि समोऽहं सर्वभूतेषु न मे द्वेष्टे स्त्रीण प्रियाः ते भजन्ति तु मां भक्त्या मयि तेजेषु चाप्यहम् अपि तेजसुदासुरोचार भजते मामन्यनिभात् साधुरेव समन्तव्या सम्यगव्यवस्थितो हि सः शीघ्रं भवति प्रहरणात्मा स्वसुकान्तिं निगच्छति कौन्तेय प्रतिजानैः न मे भक्ता प्रणश्यते मा हि पार्थव्यवाश्रित जयपि स्युपापर्योनयः श्रियो वश्य
सदा शूद्रास्ते अभिजानति परां गतिं किं पुण्यब्रह्मणः पुण्यमत्ता राजसस्तदा अनित्यं सुखं लोकं इमं प्राप्य भजस्व मां करुणा भव मद्भक्तो मज्जाति मम नमस्कुरु मामे पश्यसि दुःखीवात्मानं मत्परायणः
मतामस्मिन्निति रश्मिन् जिगेषितां मौनां चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं जजामि सर्वभूतानां बीजं तदमर्जुन तदस्मि विना च तस्यान्मया भूतं चराचरं नानोऽस्ति मम दिव्यानां विभूतिनां परं तप एष दुधे सतः प्रोक्तो विभूते विस्तरो मया जज्जत विभूतिमस्मत्सत्त्वं दुर्मतिरगमेव वा तथा देवागत्वागच्छ त्वं मम तेजो अंशसमद्भवाम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृतस्नमेकांशेन स्थितो जगात् ओम जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योग नाम दशम अध्याय कृष्णाय गोविंदाय गोविंदवल्लभाय स्वाहा राधा कृष्णाभ्याम चरणारविंद युगले समर्पयामि ओम श्री परमात्मने नमः। अथ एकादश अध्याय विश्वरूप दर्शन अर्जुन उवाच मदनुग्रहाय परमं गुह्यं अध्यात्मसंगीतं जतद्वयक्तं वचस्तेन मोहोऽयं विगतोऽयम् भवाप्ययूहि भूतानां श्रुतो विस्तरसो मया तत्त्वः कमलपत्राक्ष माहात्म्यमपि च व्ययम् एवमेतदात त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमेश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया दृष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मनाभ्ययं श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृशपूर्वाणि पश्याश्चर्याणि भारत यहि कृतं जगत्कृतस्नं पश्याद्य सचराचरं मम देहे गुडाकेशं चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुं मनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमेश्वरं संजुवाच एवमुक्त्वा ततो राजन् महायोगेश्वर हरिः दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यनेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतो मुखम् पदी सूर्यसहस्रस्य भवेज्जुगपदोत्थिता यदि वा सदृशी सा स्यात् भास्करस्य महात्मनः तद्रीकस्तं जगत्कृतस्नं प्रविभक्तमनोकथा आपश्यते देवदेवस्य शरीरे पाण्डवस्सदा तदः स विस्मयाविष्टो हृष्टराम धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरवासत अर्जुनोवाच पश्यामि देवांस्तव देवदेहे सर्वां सदा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्ता मुष्टिं च सर्वानुरङ्गाश्च दिव्यान् अनेकबाहूर्णत्र नेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपां नान्तं न मध्यं न पुनस्तपादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां धुनिदीक्षं समन्तादीप्तनाल्पदीप्तिमप्रमेया त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतं धर्मगुप्ता समस्तस्तं पुरुषो मतो मे अनादिमध्यन्तम् अनन्तवीर्यमनन्तपाहुं सूर्यनेत्रं पश्यामि त्वं दीप्तभूता शक्तवक्त्रं सुते सुता विश्वमिदं तपन्तं व्याप्या पृथिवी च्योमितरमन्तरं हि व्याप्तं त्वयिकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपं मुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मनम् अमिहिं पांशुरसङ्गा विशन्ति केचिद्भिदाः प्राञ्जलय शृण्वन्ति स्वस्तियुक्ता महर्षिसिद्धसङ्गाः स्तुवन्ति त्वं स्वस्तिभिः पुष्कळाभिः रुद्रादित्यावसवोजे च साध्या विश्वश्विनौ मरुतश्च अस्मपाश्च गन्धर्वचख्यासुरसिद्धसङ्गा वीक्ष्यन्ते त्वां विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहुदुरं बहुद्रष्टालकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहं नवस्पृशं दीप्तमनेकवर्णं व्यतानिनं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णो दृष्टाकराणि च ते मुखानि दृष्टेव कलानलसन्निभानि दिशो जनानि न लभे च शर्म प्रसीद देवे जगन्निवास
प्रसीद देवेश जगन्निवास प्रसीद देवेश जगन्निवास अभिचन् त्वं धृतराष्ट्रस्य पुत्रः सर्वे सहेवा नीलपालसङ्गी भीष्मद्रोणः सुतपुत्र सुधासौ सहास्मदीयरपि जोदमुक्षिः वक्त्राणि चेतोरमाणाभिसन्ति दृष्टा करालानि भयानकानि केचिद् विलग्ना दशानन्तरेषु सदृश्यन्ते चुर्णेते यथा नदीनां बहवो अम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिवि ज्वलन्ति यथा प्रदीपं ज्वलन्तं पतङ्गा विशन्ति नाशया समुद्रवेगाः तथैव नाशाय विशन्ति लोकास्तवामि वक्त्राणि समुद्रवेगाः लैलिह्यशीघ्रसमान समन्तालोकान् समग्रान् वदनै ज्वलर्दभिः तेजोर्भिरापूज्य जगत् समग्रं भास्तस्तभोग्राः प्रपतन्ति विष्णो आख्याहि मेनो भवानुरुग्ररूपो नमस्तु ते देवपरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि वदनामि तव प्रकृतिं श्रीभगवानुवाच काले अस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः रते अपि त्वां न भविष्यन्ति सर्वे च अवस्थिता प्रति प्रत्यनिलेकेषु योद्धः तस्मात् त्वम् उत्तिष्ठजसो लभस्व जित्वा श्रुतं भुक्ष्य राज्यं समृद्धं मयिर्वेदे निहर्तः प्रभो पूर्वमेव लभितमात्रं भव सत्यसाचीन् द्रोणं च भीष्मं च द्रुतं च कर्णं यथान्यन्यपि युद्धवीरान् मया हतास्त्वं जहिम व्यतिष्ठा युद्धस्य चेता सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेमान किरीटी नमस्कृत्वा भय एवाहं कृष्णं सद्गतं भीतः प्रणम्य अर्जुन उवाच केशव प्रकृत्या जगत्प्रभुस्यते च रक्ष्यन्सि भीतानि दिशो द्रवन्ति सर्वमनस्यन्ति च सिद्धसङ्गाः कस्माचरेण वैरन्महात्मानं गरीयसे ब्रह्मणवाद्यादिवासः त्वमक्षरं सदसमं परं त्वमादिदेवः पुरुषः पुराणस्तमस्य विश्वस्य परं विधानं वेतासि वेद्यं च परं च नाम त्वया त्वं विश्वमनन्दरूपा वायुर्जमग्निवरुणः ससङ्ग प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते सुसहस्रकृत्वा पुनश्च भूयो वि नमो नमस्ते नमः पुरुषते नमस्ते सर्वत एव सर्व अनन्तवीर्यादि विक्रमस्त्वं सर्वं समाप्नोषि तपसि सर्व सखे दिमत्वा प्रसवं प्रयुक्तं हे कृष्ण हे जाधव हे सुखेति अजानता महिमानं भवेदं मया प्रमाणात्मनेनापि प्रजामहासार्थमसत्कृतोऽसि विहारसज्जासनभोजनेषु एकोधवा वा पूज्यते तत्सम्यक्ष्यं तत्ख्यामहे त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य तोमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिककुतोऽन्यलोकत्रये अप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमिषमीढ्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियाय हर्षितदेव सोढुम् अदृष्टपूर्वं दृहर्षितोऽस्मि दृष्ट्वा भयेन च प्रवीक्ष्य न मनो मे तदेव मे दर्शय देवरूपं प्रसीददेवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन दर्वाजुर्नेदं रूपं परं दर्शितमात्मयोगा तेजोमयं विश्वमनन्तमाद्यं जन्मेत त्वदनेन दृष्टपूर्वं न वेदजज्ञाधेन निर्ण्यचान्यैर्न च क्रियाभिर्न तपुभिरुग्रैः एवं रूपः शक्याहं लोके द्रष्टुं त्वदनेन प्रवीरा मादे व्यदा वाच विमुढभाव दृष्टारुमेदम् यपेतभिः पीडेपिता मनः पुनस्त्वं तवेव मे रूपमिदं प्रपश्य सञ्जयोवाच इत्यर्जुनं वासुदेव तथोक्त्वा स्वभोगं वसयामास भूयः आश्वाय शयामास च भीतमेनं भूत्वा पुनः सौम्यव्यापूर्महात्मा अर्जुनोवाच दृष्टे त्वमानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि सम्पृतः सचिता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दशमिदं रूपं दृष्टवानसि जन्मना देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदेन तपसा न दानेन चेजया शक्य एवं विदो द्रष्टुं दृष्टवानसि मन्यथा भक्त्या त्वन्यया शक्ये अहमेव
అహమంగిధ అర్జున జ్ఞాతం ద్రష్టం చ తత్వేన ప్రవిష్టం చ పరంతప మత్కర్మ మత్పరమో మద్భక్త సంగవర్జిత నిర్వరై సర్వభూతేషు జహ స మామేతి పాండవ. ఓం శ్రీ రాధాకృష్ణాభ్యాం చరణార్వింద జుగళే సహ సమర్పయామి. ఓం అథ ద్వాదశ అధ్యాయ భక్తి యోగ అర్జునోవాచ. एवं सततजुक्ता जे भक्ता स्वां परिउपासते जे चाप्यक्षराभ्यक्तं ते संगे जुगवित्तमः. श्रीभगवानुवाच मया वेश्यामनो येमां नित्यजुक्ता उपासते श्रदया परयोपेतास्ते मे युक्ततमामदः. जे त्वक्षरं निर्निश्चयम् अव्यक्तं परिउपासते सर्वत्र गमचिन्त्यं च कुटस्थमचलं ध्रुवं संयमम् इन्द्रियग्रामं सर्वत्र समबुद्धयः. ते प्राप्नुवन्ति मामेव सर्वभूत हितेरतः क्लेतो क्लेशो अधिक सर्वशेषाम् अव्यक्तसक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवत् अभिवाप्यते. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते. तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया भेषितचेतसा. मयैव मन आधत्स्व मयि बुद्धिं निवेशय निवशिषसि मयैव अथ ऊर्ध्वं न संशय. अथ चेतं नमास् समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि छक्तुं धनञ्जय. अभ्यास సమర్థవసి మత్కర్మ పరమో భవ మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. అధీతలపి శక్తోసి కర్తుం మజ్జోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. శ్రేయో హి జ్ఞానం అభ్యాస ధ్యాన ధ్యానం విశిష్యతే ధ్యాన కర్మ ఫలత్యాగస్త్యాగాచ్ఛంతి నిరంతరం. अद्विष्ट सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समदुःख सुखाख्यमी संतुष्टः सततम् योगी जतात्मा दृढनिश्चयः. मयर्भिदमनर्बुद्धिर्जो मद्भक्तः स मे प्रियः. सुजस्मान्न दीजते लोको लोकान्न दीजते च जः. हर्षामर्षो भयोद्वेगैर्मुक्तो जः स च मे प्रियः. अनपेक्ष्यः सुचिरदख्य उदासीनो गतव्यथः. सर्वारम्भपरित्यागी जो मद्भक्तः स मे प्रियः. जो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति. शुभ शुभ परित्यागी भक्तिमञ्जः स मे प्रियः. समः शत्रौ च मित्रे च तथा मानोपमानयोः. शीतोष्ण सुख दुःखेषु समः सङ्गः विवर्जितः. तुल्यनिन्दासु त्रिमौनी सन्तुष्ट येन केनचित् अनिकेत भक्तिमान्वय प्रियो नरः. जेतु धर्म्यामृतमेदं चतुक्तं परिवासते सदा नाम परमा भक्तास्ते प्रियः. ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगं द्वादशोऽध्यायः. श्रीकृष्णाय गोविन्दाय गोविन्दोल्लवाय स्वाहा. ॐ पूर्वस्व राधाकृष्णाभ्यां चरणार्विन्दे पुष्पां समर्पयामिन्देन गुरुसुधाय. अथ त्रयोदशोऽध्याय श्री श्री परमात्मने नमः. क्षेत्र क्षेत्रज्ञ विभाग योग श्री भगवान वाच इदं शरीरं कौन्तेय क्षेत्रमित्य विधीयते. एतज्जो वेदी त्वं प्राहु क्षेत्रज्ञैः तद्युतः. क्षेत्रज्ञं चापि मां वेदि सर्वक्षेत्रेषु भारत. क्षेत्र क्षेत्रज्ञयो ज्ञानं जतत् ज्ञानं मम. तत्क्षेत्रं च जातृक् च जदिविकारि ततश्च यत् स च जत्प्रभावश्च तत्समासेन मे शृणु. ऋषभि बहुधा गीतं छन्दोर्विभेदे कृता ब्रह्मसूत्रपदैश्चैव हेतुर्मद्विनिश्चितैः. महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च. इन्द्रियाणि दशकं च पञ्चचेन्द्रियगोचराः. इच्छा द्वेषः सुखं दुःखं सङ्घातचेतनधृतिः. एतत्क्षेत्रं समासेन सविकारम् उदाहृताम्. अवानीत्वमदम्बित्वमहिंसा ख्यान्तिराजर्वम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रह. इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च. जन्ममृत्युजराव्याधिदुःखदोषानुदर्शनम् आसक्तिरनश्रविशृङ्गः पुत्रदारा गृहादिषु. नित्यं च समचेतत्वमिष्टानिष्टोपपतिषु. मयि चानन्ययोगेन भक्ति अव्यभिचारिणी विभक्तदेशसेवित्वा अतिसर्जनसंसदि. अध्यात्मज्ञाननितत्वं तत्त्वज्ञानार्थदर्शनम्. एतद्ज्ञानमिति प्रोक्तम् अज्ञानं जततोऽन्यथा. ज्ञेयं जतत् प्रवक्ष्यामि जज्ञत्वामृतमस्मते.
अनादिमत्परं ब्रह्मणाश्रतान्नासदुच्यते सर्वतः पाणिपादं तत्सर्वतोऽखि शिरोमुखं सर्वतः श्रुतिवल्लोके सर्वमां प्रति तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभूतेव निर्गुणं गुणभुक्तं च बहिरन्तश्च भूतानां चरं चरमेव च सूक्ष्मत्वादविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमेव च स्थितं भूतर्वतुं च तद्ज्ञेयं रश्मिषु प्रभविष्णु च ज्योतिषामपि तज्ज्योति तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य स्थितम् इति केवलं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तः एतद्विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विदज्ञादिभवगुहापि विकारश्च गुणश्चैव विधि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृत्युच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुक्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गस्य सत्सद्योदि जन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहे अस्मिन् पुरुषः परः य एव वेति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि न स्वभूयभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मनात्मना अन्यसङ्ख्येन योगेन कर्मयोगेन चापरे अन्येतेव मजानन्दः श्रुत्वा निभ्य उपासते ते अपि चादितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं सावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विधि भरतश्रव सर्वं सर्वेषु भूतेषु तिष्ठतं परमेश्वरं विनश्यत् स्वविनिश्यन्तं यः पश्यति स पश्यति समं पश्यं हि सर्वत्र समवस्थितमीश्वरं न हि न्यस्त्यात्मनात्मानं ततो याति परं गति प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानं कर्तारं स पश्यति यदा पृथक् भावमेकं स्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मा अयम् अव्ययः शरीरस्थो विकुन्तेय न करोति न लिप्यते यथा सर्वगतं सूक्ष्म एकादशं नो लिप्यते सर्वत्रावस्थितो देहे तथात्मनो लिप्यते यथा प्रकाशयति क्यः कृष्णं लोकमिमं रवि क्षेत्रक्षेत्रज्ञोरव्यमनन्तर अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च जे विदुर्जान्ति ते परां ओय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशाध्यायः ॐ क्लीं कृष्णाय गोविन्दाय गोविन्दोल्लवाय स्वाहा पूर्वस्व राधाकृष्णाभ्यां चरणारविन्दतुकुले त्रिभुजस्वाहां समर्पयामि नमस्कारं करिष्यामि वन्देन करगुष्ठिविधाय श्रीपरमात्मने नमः चतुर्दशोऽध्याय गुणत्रयविभागयोग श्रीभगवानुवाच परं भय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं जद्गत्वा मुनयः सर्वे परां सिद्धिमतो गताः इदं ज्ञानमुपासित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कुन्तेय मूर्तयः सम्भवन्ति यः तासं ब्रह्मवैहद्योनिरहं बीजप्रदापिता सत्त्वं रजस्तमैति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महावाहो देहे देहिन्नव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनायं सुखसङ्गेन दध्म बध्नादि ज्ञानसङ्गेन चानघ रजोरागात्मकं विधि तुष्णासङ्गसमुद्भवं तन्निबध्नादि कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादस्य निद्राभिस्तनिबध्नादि भारत सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमादृत्य द्युतमः प्रमादे सञ्जयत्युत रजस्तमाश्च विभूव सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तदा सर्वद्वारेषु देहे अस्मिन् प्रकाशोपजायते ज्ञानं जदा तदा विद्या त्रिभूतं सत्त्वमित्युत लोभः प्रकृतिरारम्भः कर्मणः समः स्पृहा रजस्य तानि जायन्ते प्रभृते भरतस्रव अप्रकाशो अप्रवृत्तिश्च प्रमादो मोह एव च तमस्य तानि जायन्ते विभृते गुरुनन्दन यदा सत्त्वे प्रभृते तु प्रलयं जाति देहभृत् तदोतमभिधां लोकान् प्रतिपद्यते
रजसि प्रलयं गत्वा कर्मसंगिषु जायते तथा प्रलीनमस्तमसि रजोनिषु जायते कर्मणः सुकृतस्याहु सात्विकं निर्मलं फलं रजसस्तु फलं दोखम् अज्ञानं तमसः फलं सत्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमहु तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छति सत्वस्ता मध्ये तिष्ठन्ति राजसः जघन्यगुणभृदृष्टा अधो गच्छन्ति तामसः नान्यं गुणेभ्यः कर्तारं दृष्टान् पश्यति गुणेभ्यश्च परं वेति मद्भावं स्वधिगच्छति गुणानेतान्नतित्यत्रिहिन् देहि समुदेहि समुद्भवान् जन्ममृत्युजरादुक्षे विमुक्तमृतमश्नुते अर्जुनोवाच कैर्लिङ्गे स्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथं चेतां स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रभृतिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रभृतानि न निभृतानि कङ्क्षति उदासीनो उदासीनो गुणैर्जो न विचाल गुणा वर्तन्त इत्येव जो अवति तिष्ठति नङ्गते समदुःख सुख स्वस्थः समलोष्टाश्वक काञ्चनः तुल्य प्रिया प्रियो धीरस्तुल्य निन्दात्मसंस्तुतिः मानापमानयो तुल्यस्तुल्यो मित्रा हरिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः सौच्यते माञ्चोऽभ्यविचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठा मम मृत्युस्य व्ययस्य च शाश्वतस्य धर्मस्य सुखस्य कान्तिकस्य च ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागो नाम चतुर्दशाध्यायः ओं श्रीकृष्णाय गोविन्दाय गोविन्दोल्लवाय स्वाहा पूर्वस्व राधाकृष्णाभ्यां चरणारविन्दजुगले भक्तिपुत्रपुष्पाञ्जलिं समर्पयामि ओं श्री परमात्मने नमः पञ्चदशी अध्याय पुरुषोत्तमयोग श्री भगवान् वाच ऊर्ध्वमूलं महासाखं अश्वतं प्राहुर्वेयं छन्दासि यस्य पर्णानि जस्तं वेदस वेदवेत् अधश्च ऊर्ध्वं प्रसुदातस्य शाखा गुणप्रवृद्धा विषय प्रबलाः अधश्च मूलानि अनुसन्ततानि कर्माणुबन्धिनि मनुष्य लोके न रूपमसेह ततोपलभ्यते नान्तो चादिर्न च सम्प्रतिष्ठा अश्वत्थवेनं सुदृढमूल असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निपतन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये जतः प्रवृत्तिः प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गै गच्छन्त्यमूढाः पदम् अव्ययं तत् न तद्भाषयते सूर्यो न ससङ्ग न पावकः जद्गत्वा निर्मतन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं तदाप्नोति तथाप्युत्क्रामति स्वरः गृहीत्वैतानि सञ्जाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनुष्ठायं विषयानुपसेवते उत्क्रामं तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तयोगिनश्चैनं पश्यन्तस्मिन्नवस्थितं जतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसः जतादित्यगतं तेजो जगद्भासयत अखिलं जचन्द्रमसो जताग्नौ तथेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि च औषधिः सर्वाः सोम भूत्वा रसात्मकः अहं वैशानरो भूत्वा प्राणिनं देहमाश्रितः प्राण अपानसमायुक्तं पचाम्यलं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृतिध्यानोपहनं च वेदेश्च सर्वैरहमेव वेद्यो वेदान्तकृद् वेद वेदेव चाहं द्वाविमो पुरुषो लोके क्षरश्चक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः जो लोकत्रयमाविश्य विभर्तव्य ईश्वरः जस्मात्ख्यरमतीतो अहम् अक्षरात् अपि च उत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः जो मामेव समूढो नानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदम् उक्तं मया नभ एतद् बुद्ध्वा बुद्धिमान् स्यात्कृत्य कुश्चित्य भारत ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोग नाम पञ्चमोऽध्यायः ओकपञ्चदशोऽध्यायः ॐ क्लीं कृष्णाय गोविन्दाय गोपीनल्लवाय स्वाहा पूर्वस्व राधाकृष्णाभ्यां
चरणारविन्दजुगले भक्तिपुतकुष्माजलिं समर्पयामि नन्देनाकरकृष्टी विधाय। श्री परमात्मने नमः। षोडशोऽध्याय दैवासुर संपद विभाग योग। श्री भगवान वाच अवयम सत्व संसुदि ज्ञान योग्य व्यवस्थिति दानम नमस्त संज्ञस्य यज्ञस्य स्वाधाय स्तवार्जव अहिंसा सत्यम क्रोधस्त्याग सन्धि रूपेशुनम दया भूतेश्व लोलुप्पम आदर्भम हीरचापलम तेजाख्यमाधृति शोच मद्रेहो नातिमानिता भवन्ति संपदं दैवीम अभिजातस्य भारत दम्भो दर्पाभिमानश्च क्रोध पारुष्यमेव च अज्ञानम् अभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद विमोक्षाय निबन्धाय सुरीमता मासु च सम्पदम् दैवीमे जतोऽसि पाण्डव यौन्भूतसृगो लोके अस्मिन् दैवी आसुरेव च दैवविस्तरसः प्रोक्त्वा आसुरम् पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान् विदुरासुराः नौ शौचं नापि चाचरो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वर अपरस्परं सम्भूतं किमन्यत् कामहेतुकम् एतां दृष्टिम् अष्टभ्य नष्टात्मनो अल्पबुद्धयः प्रभव्यन्त्युग्रकर्माणः ख्ययाय जगतो हिताः काममाश्रित्य दुष्परं दम्भमानः मदान्विताः मोहाद्गृहीत्वा सद्ग्रहान् प्रवतन्ते शुचिप्रताः चिन्तान् अपरिमेयां च प्रलयन्तामुपाश्रिताः कामपो भोग परमा एतावदिति निश्चिताः आशापाश सदैवर्धा कामक्रोध परायणः इहन्ते कामभोगार्थमन्ययोऽर्थनार्थ सञ्चयान् इदमद्य मया लब्धमिमं प्राप्यस्य मनोरथाम् इदमस्ति तदपि मे भविष्यति पुनर्धनाम् असौ मया हता शत्रुर्हनिश्च चापरानपि ईश्वरहमहं भोगी सिद्ध्योऽम्बलवान् सुखी आढ्यो अभिजनवानस्मि कुन्ते अस्ति सदृशमया जक्षे दास्या विमोदिश्य इति ज्ञानविमोहितः अनेकचित विभ्रान्ता महोजालसमावृताः प्रसक्ताः कामभागेषु पतन्ति नरके अशुचौ आत्मसम्भाविताः स्तब्धा धनमाना मदान्विताः जजन्ते नाम यज्ञस्य दम्भेन विधिपूर्वकम् अहंकारं बलं दर्पं काम क्रोधं च संश्रितः आत्मन परदेहेषु प्रतिष्वन्तो अभ्य सुयकः ताहं दिश्यत क्रूरान् संसारेषु नराधमान् क्षीपाम्यजस्रामशुभानुसरीषे भजोनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मां प्राप्येव कुन्तेय ततो जान्त्यधमां गतिं त्रिविधं नरके सेदं द्वारं नाशनमात्मनः कामः क्रोधस्तदा लोभ तस्मादित्रयं त्यजेत् एतैर्विमुक्तः कुन्तेय तमोद्वारे स्त्रीभिर्नरा आचरत्यात्मनः श्रेयस्ततो जाति परां गतिं यः शस्त्रविधमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रप्रमाणं ते कार्यकार्य अभ्यस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुं यः हर्षि। ॐ योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसंपद्विभागयोगो नाम षोडशोऽध्यायः। ॐ श्री कृष्णाय गोविन्दाय गोपीयन्नोल्लवाय स्वाहा पूर्वस्व राधाकृष्णाभ्यां चरणारविन्दजुगले भक्तिपुष्पाञ्जलिं समर्पयामि नमस्कारं करिष्यामि गन्धेन करगुष्टे विधाय। ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्याय श्रद्धात्रय अविभाग योग। अर्जुनोवाच ये शास्त्रभिः मूर्तसृज्या जजन्ते श्रद्धया नीत्वा तेषां निष्ठा तु का कृष्णसत्त्वमः रजस्तमः। श्रीभगवानुवाच श्रीविदा भवति श्रद्धा देहीनां स स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा श्रवस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः जो जच्छद्रः स एव सः जजन्ते सात्विका देवान् चख्यरक्ष्यांसि राजसः प्रेत्रान् भूतगणांश्चान्ये जजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः करोषयन्तः शरीरस्थं भूतग्रामचेतसः मां चैवन्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वमपि सर्वस्य त्रिविदोः दीप्रियः यज्ञस्तपस्वस्तादानं तेषां वेदमिमं शृणु आयुः सत्त्वबलारोग्यसुखवृद्धिविवर्धनः रस्याः सिद्धाः स्थिराहृद्य आहारः सात्विकप्रियाः कुटुम्बत्वं लालम्बना
तुष्ट्या तिष्ठ्रमनरुग्रवादिनः हरः राजसशिष्ट्याः गुहसुकामयाप्रदाः जज्जामं गतरसं ज्योतिप्रयूषितं जजात् उचिष्टमपि चार्विधं भोजनं तामसप्रियम् अफलाकाङ्क्षीभिजज्ञोभिधि दृष्टो जलत् इज्यते द्रष्टव्यमेव इति मनः समाधाय सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव जात् भज्यते भरतश्रेष्ठा तङ्गज्ञं विधिराजसं विधिहीनं सुष्टाणं मन्त्रहीनं दक्षिणं सदा विरहितं यज्ञं तामसं परिचख्यते देवदीज गुरु प्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्य अहिंसां च शारीरं तपोच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च जात् स्वाध्यायाभ्यसनं चैव वाङ्मयं तपोच्यते मनः प्रसादः सौम्य त्वं मौनः आत्मनः विनिग्रहः भावं संशुधीरित्येति तपदो माम मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षीभिर्युक्तैः सात्विकं परिचख्यते सत्कारमानपूजार्थं तपोलम्भेन चैव जात् क्रियते तदिह प्रोक्तं राजसञ्चलं ध्रुवम् मूलग्रहेणामात्मनो जत्पीडया क्रियते तपः परोष्येत् साधनार्थं वा तदा समाहृतं दात्येवमिति जदानं दीयते अनुपकारिणे देशे काले च पात्रे च तदानं सात्विकं स्मृतं जतु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परक्लिष्टं तदानं राजसंस्मृतम् अदेशकाले जदानां पात्रेभ्यश्च दीयते असत्कृतमज्ञातं तदाम समाजाहृतम् ओं तस्थि निर्देशो ब्रह्मणस्त्रिविद स्मृत ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहितः पुरा तस्मादो मित्युदाहृत्य यज्ञदान तपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मुख्यकाङ्क्षीभिः सद्भावे साधुभावे च सदित्यदेत् प्रपूज्यते प्रशस्ते कर्मणि तथा जच्छद्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्मे चैव तदीयर्थं सदित्येऽभिवाधीयते अश्रद्धया हृतं दत्तं तपस्ततं कृतं च जात् असदित्युद्यते पार्थ च ददन्ते कृत्यो न य ॐ जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे स्वधात्रयविभागलोको नाम सप्तोऽध्यायः ॐ क्लीं कृष्णाय गोविन्दाय गोविन्दोल्लवाय स्वाहां पूर्वस्वः राधाकृष्णाभ्यां चरणारविन्दजुगले मुक्तिपुत्रकुसुमाञ्जलिं समर्पयामि ॐ श्रीपरमात्मने नमः अथ अष्टादशे अध्यायः मुख्यसन्न्यासयोग अर्जुन उवाच सन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथकेषु निषूदना श्रीभगवान् उवाच काम्यानां कर्माणां न्यासं सन्यासं कवयो विदुः सर्वकर्मफलत्यागं राहुस्त्यागं विचक्षणाः त्याजं दोषपदित्येक कर्मप्राहुर्मनीषिणः यज्ञता न तपः कर्म न त्याजमिति चापुरे निश्चयं शृणु मे तत्र त्यागे भरत सतम त्यागो हि पुरुष व्याघ्र त्रिविधः सम्प्रकृतितः यज्ञदान तपः कर्म न त्याजं कार्यमेव तत् यज्ञदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतम् उत्तमां नियतस्य तु सन्न्यासः कर्मणो नोपपद्य पद्यते मोहातस्य प्रतित्यागस्तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्विकमतः न द्वेष्टकुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधाविच्छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माणि अशेषतः जस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्म कर्मणः फलं भवत्यत्यागिनं प्रीत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सङ्ख्यीकृतानि प्रोक्तानि सिद्धये सर्वकर्माणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधां विविधाश्च पृथग् चेष्टा दैवं चैवात्र पञ्चमाम्
शरीरा वाङ्मयोर्भिजत् कर्म प्रारभ्यते नरः नाज्यं वा विपरीतं वा पञ्चेति तस्य हेतवः श्लोक तत्रैवं सति कर्तार आत्मानं केवलं तुजः पश्यत्य कृतबुद्धित्वा न सपश्यति दुर्मतिः यस्य नाहं कृतो भावो बुद्धि यस्य न लिप्यते हत्वासि न इमान् लोकान् नाहन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः ज्ञानं कर्म च कर्ता च त्रिविधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि सर्वभूतेषु जैनेकं भावमव्ययमीक्ष्यते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु जज्ञानं ज्ञानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विधिराजसम् जतो कृतस्न वदेकस्मिन् कार्यसक्तमहेतुकम् अत्वार्थ पदप्लवं च तत्त्वमसाधुकृतं नियतं सङ्गरहितं रागद्वेषतः कृतम् अफलप्रेप्सो न कर्म जतत् सात्विकमुच्यते जतु कामे पशो न कर्म साहङ्कारेण वा पुनः क्रियते बहुलाशयं तद्राज समृदाहुतम् अनुबन्धं खेयं हिंसा मनक्षवेक्ष्य च पौरसं मोहादारभ्यते कर्म जतता समुच्यते मुक्तसङ्गो अहङ्वादी धृत्यो सा समन्वितः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सत्विक उच्यते रागिकर्मफलप्रेप्सु लुब्धो हिंसात्मक शुचिः हर्षशोकान्वितः कर्ता राजसः परकीर्तितः अजुक्तः प्राकृतः स्तब्धः सठो नैष्कृतिको अलसः विषादिदीर्घसूत्री च कर्ता तामस उच्यते बुधेर्भेदं धृतेश्चैव गुणस्तत्रिभेदं शृणु प्रोच्यमानवशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्यक्राज्ये भयावहे बन्धं मोक्षं च जावेति बुद्धिः स पार्थ सात्विकी जया धर्मम् अधर्मं च कार्यं च कार्यमेव च अजथावत् प्रजनाति बुद्धिं स पार्थ राजसी अधर्मं धर्ममिति जा मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः स पार्थ तामसी धृत्यामय जया धारयते मनः प्राणेन्द्रियक्रियः योगेनाभ्यचारिण्या धृतिः सा पार्थ सात्विकिः जया तु धर्मकामार्थं धृत्या धारयते अर्जुन प्रसङ्गेन फलाङ्काङ्क्षी धृतिः सा पार्थ राजसी जया स्वप्नं भयं शोकं विषादं मदमेव च न विमुचन्ति दुर्मेधा धृतिः सा पार्थ तामसी सुखं दितानि त्रिविधं शृणु मे भरतश्रव अभ्यासाद् रमते यत्र दुःखान्तं न निगच्छति जतदग्रे विषमिव परिणामे अमृतोपमं यत् तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसाद च विषयेन्द्रियसंयोगात् जतदग्रे अमृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमोदतत् तथा समश्रुताहृदं न तदसि पृथिव्यां वा देवि देवेषु वा पुनः सत्त्वं प्रकृति जैमुक्तं यदिभिः स्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः समोदमस्तपशौचं खान्तिर्राजर्मेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजं शौचं तेजधृतिराक्ष्यं युद्धे चाप्यपलायणं दानमीश्वरभावश्च क्षेत्रं कर्मस्वभावजं कृषिगोरक्षवाणिज्यं वैश्यकर्मस्वभावजं परिचर्यामग्मजं कर्म सुदर्श्याभिस्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणादमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मविगुणः परधर्मात् स्वनुतिष्ठात् स्वभावनियतं कर्म कुर्वाप्नोति क्लिबिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृतः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोधमे समासेनैव कुन्तेय निष्ठाज्ञानस्य जापरा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्यश्च श्रद्धादीन् विषयांस्त्यक्त्या रागद्वेषो विद्युष्य च
विभक्त सेवी लघ्वासी जतवाक्व कायमानस ध्यान योग परम नित्यम वैराग्यम समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शांतो ब्रह्म भूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा न शोचति न कांक्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मम विजानाति जावन् जस्मासि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशदे तदनन्तरं सर्वाकर्मण्यपि सदा कुर्वाणो मदव्यपाप्रश्रयः मत्प्रसादार्मवाप्नोति शाश्वतं पदमम् अव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धिर्जोगमुपासित्य मच्चितः सततं भव मच्चितः सर्वदुर्गाणि मत्प्रसादाच्च तरिष्यसि अथ चेत्त्वम् अहङ्कारान्न शोष्यसि विनङ्क्ष्यसि। यत् अहङ्कारमाश्रित्य न जस्यैति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां निजोक्ष्यते स्वभावेन कौन्तेय निबद्धाश्वेन कर्मणा कर्तुं नेच्छसि जन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृदये अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि जन्त्रारूढानि मायाया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वत। इति ते ज्ञानम् आख्यातं गुह्यात् गुह्यत्तरं मया विमृश्यै तत् तेषेण यथेष्टसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढोमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मज्जाति मां नमस्कुरु मामेव स्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं भज अहं त्वं सर्वपापेभ्यो मुक्षयिष्यामि मा शुचः इदं ते नातपस्काय नाभ अभक्ताय कदाचन न च श्रुष्यवे वाच्यं न च माञ्जो अभ्यसूयति जयिमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिमयी परां कृत्वा मामेवेष्यतास्संशयः न च तस्मान् मनुष्येषु तस्मिन् मे प्रियकृतमः भविता न च मे तस्मात् अन्यः प्रियोतर भुवि अध्यक्ष्यदस्यते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाह मिष्टः स्यामिति मे मतिः श्रद्धावान् न सूयश्च शृणुयादपि जो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम्। कचिदेतत् श्रुतं पार्थ तूकेयाग्रणेन चेतसा कचिदज्ञानसमोह प्रनष्टस्ते धनञ्जय। अर्जुनोवाच नष्टो मोह स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देह करिष्ये वचनं तव। सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमशृणौ मद्भूतं रोमहर्षणं व्यासप्रसादात् श्रुतवानेद्गुह्यं यहं परां योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्कृत्य संस्कृत्य संवादमिमं मद्भूतं केशवार्जुनयोः पुण्यं पुष्यामि च मुहुर्मुहुः तच संस्कृत्य संस्कृत्य रूपम् अत्यद्भुतं हरेः विस्मयो ये महान् राजन् पुष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिर्धवानितिर्मतिर्मम। श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगनामस्तस्य अध्यायः। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजन्मोल्लवाय स्वाहा। ॐ भूर्वस्वः रः कृष्णाभ्यां चरणारविन्दजुगले भक्तिपुत्रपुष्पाञ्जलिं समर्पयामि नमस्कारं करिष्यामि वन्देन करकृष्टिविधाय। ॐ पावकान सरस्वती वाजिनि वाजिनिवते भीनाम वित्रयवतो यवस्तु ध्यावसूं ऐं महान् सरस्वत्यै नमः। Thank you.
Thank you.
ಸತು ಮಾಗಮಯ ಕಮ ಸೋಮ ಜ್ಯೋತಿ ಮೃತ್ಯೋರ್ಮಾ ಅಮೃತಾಂಗಮಯ ಅಯಂ ಮೇ ಹಸ್ತೋಯ ಭಗವಾನ್ ಭಗವತ್ತರ ಅಯಂ ಮೇ ವಿಶ್ವಭೇಷಜಗಂ ಶಿವಾಯುಮರ್ಶನ হাতে বটে দেখি বলি বল সেটাই সেইটি সেইটি ಹಾಂ
ओम जय भगवत गीत माइक्रोफोन झाली इथे माइक्रोफोन होते ओम क्ले कृष्णाय गोविंदाय गोविंद नवलाय ओम जय भगवत गीत माता जय भगवत गीत हरि कमल बिहारिणी हरि कमल बिहारिणी सुंदर सुगुणित ओम जय भगवत गीत कर्म सुमर्म प्रकाशिनी काम शक्ति हरा तत्व ज्ञान विकासिनी विद्या ब्रह्म परा ओम जय भगवत गीत निष्ठल भक्ति विधायिनी निर्मल मन हरि शरण रहस्य प्रदायिनी सब वीर सुखदारी ओम जय भगवत गीत राग द्वेष विदारिणी तारिणी मोद सदा भव भय हारिणी तारिणी भव भय हारिणी तारिणी परमानन्द प्रदा ओम जय भगवत गीत ओम जय भगवत गीत माता जय भगवत गीत आसुर भाव विनाशिनी नाशिनी तमरजनी दैवी सगुणदायिनी हरि रसिका सजनी ओम जय भगवत गीत समता त्याग सिखावनी हरि रसिका सजनी दैवी सगुणदायिनी हरि रसिका सजनी ओम जय भगवत गीत माता जय भगवत गीत समता जाग सिखावनी हरि मुख गेवाणी सकल शास्त्रों के स्वामिनी सकल शास्त्रों के स्वामिनी श्रुतियों की रानी ओम जय भगवत गीत दया सुधा बरसावनी मातु कृपा की जय हरि पद प्रेम दान कर हरि पद प्रेम दान कर अपनो कर लीजे ओम जय भगवत गीत ओम जय भगवत गीत माता जय भगवत गीत हरि कमल विहारिणी सुंदर सुगुणित ओम जय भगवत गीत माता जय भगवत गीत সমস্ত গোটে গোটে পাখ সমস্ত
करारविंदे नवदारविंद मुखारविंदे मिनिवेशयांत बटाशपत्राश्य पुटे सयानं बालां कुंदां मनसा स्मरामि ओं अग्रे गृणवात पांडवानां दुःशासनेन हृतवस्त्रकेशा तदाक्रोश नन्यनाथ गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति श्रीकृष्ण विष्णु मधुकैटभारी भक्तानुकंपी भगवान मुरारी श्रीकृष्ण विष्णु मधुकैटभारी भक्तानुकंपी भगवान मुरारी त्रायश्वमं केशवालोकनाथो त्रायश्वमं केशवालोकनाथो गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति श्रीकृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेव श्रीकृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेव जिह्वे पिबस्व मृतमेतदेव जिह्वे पिबस्व मृतमेतदेव गोविंद दामो धर्माधवेति गोविंद दामो धर्माधवेति गोविंद दामो धर्माधवेति नमस्ते परमेश्वरा त्वमेव गतिरस्माकं दया कुरु अस्माकं प्रभो त्वमेव साक्षात् परं ब्रह्म त्वमेव गतिरस्माकं प्रसीद मम कृपा सिन्धो प्रसीद मम भक्तबंधो प्रसीद आत्मबंधो भक्तबंधो दयानिधे यदाक्षर पद भ्रष्टं मात्राहीनं तु यद् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमस्तुते विसर्ग बिंदु मात्राणि पद पाद अक्षराणि च न्यूनार्धरिक्तानि खेमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष सुरेश्वर अपराध सहस्राणि क्रियन्ते अहर्निसंमया दासोऽहं इति मामत्वा क्षमस्व परमेश्वर ओंकायेन वाचा मनसेन्द्रेर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावत् करोमि यदतां सकलां परस्मै नारायणायति समर्पयामि ॐ भूर्वस्व राधाकृष्णाभ्यां चरणारविन्दजुगले भक्तिपुष्पाञ्जलि समर्पयामि ॐ
गोपियन्नोल्लवाय राधाकृष्णाभ्यां चरणारविन्दयुगले येषभक्तिपुष्पाञ्जलिं समर्पयामि नमस्कारं करिष्यामि। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। हरिः ओम शान्तिः शान्तिः शान्तिः। समस्ता लोकाः सुखिनो भवन्तु समस्ता लोकाः सुखिनो भवन्तु समस्ता लोकाः सुखिनो भवन्तु। ॐ शान्तिः शान्तिः।